लक्ष्मीकौस्तुभवक्षसं मुररिपुं शङ्खासिकौ मोदकी हस्तं पद्मपलाशताम्रनयनं पीताम्बरं शार्ङ्गिणं मेघश्याममुदारपि वरचतुर्बाहुं प्रधानात् परं श्रीवत्साङ्कमनाथनाथममृतं वन्दे मुकुन्दं मुदा। मान्याः सभायां विराजमानाः विद्वांसः एवं अत्र समवेताः अस्माकं छात्राः सर्वेपि वयं जानीमः यत् दिनत्रयात् प्रवर्तमानायाः दर्शनेषु प्रत्यक्षप्रमाणविमर्शः इति विषयिण्याः विद्वद्गोष्ठ्याः उपसंहारसत्रे वयं समवेताः स्मः। अस्य उपसंहारसत्रस्य मुख्यातिथयः भवन्ति विद्वांसः वेदवेदान्तविदः आचार्याः वासुदेवकारन्तवर्याः एवं अस्याः सभायाः अध्यक्षाः भवन्ति अस्माकं निदेशकवर्याः कविवराः ज्योतिर्विदः आचार्यः हंसधरझामहोदयाः। एतेषाम् अनुज्ञया अयम् उपसंहारकार्यक्रमः इदानीम् आरभ्यते। तत्रादौ निर्विघ्नपरिसमाप्त्यर्थम् आदौ वेदघोषम् आचरति आयुष्मान् श्रीवत्साङ्कः। हरिः ओम्। प्रजापतिरकामयत महानन्नादस्यामिति स एतावश्वमेधे महिमानावपश्यत् तावगृह्णीत ततो वीसमहानन्नादोऽभवत्। यः कामयेत महानन्नादस्यामिति स एतावश्वमेधे महिमानौ गृह्णीत महानेवान्नादो भवति। यजमानदेवत्या विवपा राजा महिमा यद्वपां महिम्नो भयतः परियजति। यजमानमेव राज्येनो भयतः परिगृह्णाति। पुरस्तात् स्वाहाकारा वा अन्ये देवाः उपरिष्टात् स्वाहाकारा अन्ये ते वा एतेष्वेव मेध्य उभयेव रुध्यन्ते। यद्वपां महिम्नो भयतः परियजति तानेवो भयान् प्रीणाति। हरिः ओम्। वेदघोषेण मङ्गलम् आचरितवते आयुष्मते श्रीवत्साङ्काय साधुवादाः। इदानीं लौकिकं मङ्गलं प्रस्तौति आयुष्मान् सुधन्वा न्यायविद्याशाखीयश्छात्रः। जय जय चिन्मुद्रकरे जय जय शृङ्गाद्रिविहरणव्यग्रे जय जय पद्मजजाये जय जय जगदम्ब शारदे सदये शारदे शरदिन्दु समानने सकल शुभदेश शारदे शरदिन्दु समानने सकल शुभदेश शारदे शरदिन्दु समानने सकल शुभदेश शारदे शरणागतवत्सले पाहि शर्मदे शारदे भवपारदे वरपारमार्थिक ज्ञानदे भवपारदे
वर पारमार्थिक ज्ञान दे अपार निज महिमान्विते अपार निज महिमान्विते कृपारसवारिधे वरदे शारदे शरणगतवत्सले पाहि शर्मदे शारदे यमनियमाद्यष्टाङ्गयोग जपसाधन संविदिते सुचरिते यमनियमाद्यष्टाङ्गयोग जपसाधन संविदिते सुचरिते यमुना भ्रातृभयापहे संयमीन्द्रादि समुपासिते दिव्यमंगल विग्रहे दयार्णवे आनंददे चैतन्यमय चिदाकारे चारुशृंगाचलवासे परदेवते शारदे शरदिन्दु समानने सकल शुभदे शारदे शरणगतवत्सले पाहि शर्मदे शारदे पाहि शर्मदे शारदे पाहि शर्मदे शारदे ಶ್ರುತಿಸುಖಯ ಶಾರದಾಂಬಾ ಪ್ರಾರ್ಥನೆಯ ಮಂಗಳಂ ಆಚರಿತವತೆ ಆಯುಷ್ಮತೆ ಸುಧನ್ವನೆ ಶುಭಾಶಿಷಃ. ಅಧುನಾ ಅಹಂ ಆಚಾರ್ಯ ವೇದಾಂತವಿಭಾಗಾಧ್ಯಕ್ಷಾನ್ ಆಚಾರ್ಯಾನ್ ಗಣೇಶೇಶ್ವರಭಟ್ಟಾನ್ ಸಂಪ್ರಾರ್ಥಯೇ ಯತ್ ಅಭ್ಯಾಗತಾನಾಂ ಪರಿಚಯಪ್ರದಾನಪುರಸ್ಸರಂ ಅಸ್ಯ ಕಾರ್ಯಕ್ರಮಸ್ಯ ಸ್ವಾಗತಂ ವ್ಯಾಹರಂತು ಇತಿ. ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಅನಂತ ಶ್ರೀ ಭೂಷಿತಾನಾಂ ಜಗದ್ಗುರುಣಾಂ ಶ್ರೀ ಭಾರತೀತೀರ್ಥ ಮಹಾಸ್ವಾಮಿನಾಂ ಚರಣಕಮಲಯೋಃ ಸಾಷ್ಟಾಂಗ ಪ್ರಣಾಮಾನ್ ಸಮರ್ಪ್ಯ ತತ್ಕರಕಮಲ ಸಂಜಾತಾನಾಂ ಜಗದ್ಗುರುಣಾಂ ವಿಧುಶೇಖರ ಭಾರತೀ ಸ್ವಾಮಿನಾಂ ಚರಣಕಮಲಯೋಃ ಸಭಕ್ತಿ ಶ್ರದ್ಧಂ ನತ್ವಾ ಮದೀಯಂ ಕರ್ಮ ಆರಭೆ. ಅಯಿ ಮಾನ್ಯಾಃ ಪರಿಸರಸ್ಯಾಸ್ಯ ನಿರ್ದೇಶಕಾಃ ಆಚಾರ್ಯಾಃ ಹಂಸಧರಛಾವರ್ಯಾಃ सभायां विराजमानाः आचार्याः वासुदेवकारन्तवर्याः एवं सभायाम् उपस्थिताः न्यायविद्याशाखायाः समन्वयकाः आचार्याः नवीनहोळ्ळमहाभागाः अन्ये च विद्वांसः विद्यार्थिनश्च. दर्शनेषु प्रत्यक्षप्रमाणविमर्शः इति विषयम् अवलम्ब्य येयं त्रिदिनव्यापिनी राष्ट्रीयसङ्गोष्ठी अत्र सम्प्रवृत्ता तस्याः अस्याः अन्तिमघट्टे वयं स्मः. इदानीं समारोपसमारोहः प्रवर्तते. वस्तुतः विचार्यमाणे अस्माकं केन्द्रीयसंस्कृतविश्वविद्यालयस्य यशोगाथायाः काचित् सीमा एव नास्ति इति अहं चिन्तयामि. यतः अस्माकम् आचार्याणां श्रीनिवासवर्किडी महाभागानां नेतृत्वे अयं विश्वविद्यालयः न केवलं भारतदेशे अपितु विश्वस्मिन् विश्वे तथा प्रसिद्धिम् आप्नोति यथा अन्यः कोऽपि संस्कृतविश्वविद्यालयः न प्राप्नोति. तत्र कारणीभूताः अस्माकम् आचार्याः श्रीनिवासवर्किडी महाभागाः. ते एव अस्याः संगोष्ठ्यां धातारः संविधातारश्च. तेषां मार्गदर्शनं तथा वर्तते यथा दीर्घं पश्यत माहृस्वम् इत्युच्यते स्मृतौ, तथा ते दीर्घदृष्टयः भवन्ति. तेषां मार्गदर्शने इयं गोष्ठी सम्प्रवर्तते, सुसम्पन्ना च. अतः आदौ तानहम् इत एव मनसा संस्मरामि. पुनश्च अद्य सभायाः अध्यक्षस्थानं
वोढुं समागताः सन्ति अस्माकं निदेशकाः आचार्य हंसधर झावर्याः। यद्यपि अद्य भानुवासरः अस्माकम् अद्य भानुवासरः एकः भानुवासरः इन्दुवासरतुल्यो जातः। आचार्याणां भवतां तु बहवः भानुवासराः इन्दुवासरतुल्याः भवन्ति। तथा कार्याणि स्थानं तादृशं वर्तते, कार्याणि तथा भवन्ति। तथापि अयं विशेषः, भवन्तः जानन्ति बहूनि कार्याणि अद्य युगपत् प्रवर्तन्ते इति, किन्तु अत्र समारोहे अहम् अवश्यं भविष्यामि। अत्र आगत्य संगोष्ठ्याः स्वरूपम् अनुभवञ्च ज्ञात्वा मदीयं वक्तव्यञ्च उपस्थापयामि इति तैः सहर्षम् अङ्गीकृत्य अध्यक्षस्थानं स्वीकृत्य अत्र उपस्थितं वर्तते। तेभ्यः अहं प्रणतिपूर्वकं स्वागतं व्याहरन् आचार्यान् नवीनहोळ्ळवर्यान् सम्प्रार्थये अस्माकं स्वागतद्योतकं पुष्पगुच्छं तेभ्यः प्रदाय स्वागतं द्योतयन्तु इति। एवमेव अस्याः सभायाः अद्य केन्द्रबिन्दुरूपेण उपस्थिताः सन्ति आचार्याः वासुदेव कारन्तवर्याः। बहवः छात्राः न जानीयुः, एते अस्माभिः न दृष्टाः, एते के प्रथमवारं पश्यन्तः स्मः इति केचित् छात्राः चिन्तयेयुः। किन्तु विद्वांसः तादृशाः भवन्ति, प्राचीनाः विद्वांसः विशिष्य, ये प्रसिद्धिम् अथवा अन्यविधं सम्माननं धनं वा बहु तथा नेच्छन्ति। तैः विद्या अधिगता, सा विद्या एव तान् रक्षति। एवं रीत्या विचार्यमाणे आचार्याः वासुदेव कारन्तवर्याः वस्तुगत्या वेदान्तिनः। ये गुणाः वेदान्तिषु अवश्यं भवेयुः, अद्वेष्टा, सर्वभूतानां मैत्रः, करुण एव च, तादृशाः गुणाः एतेषु भवन्ति। भवन्तः एतेषां नाम श्रुतवन्तः स्युः, कीर्तिशेषाः नारायणभट्टवर्याः, ये सर्वदा अस्माभिः संस्मर्यन्ते, स्मर्तव्याः। अत्र शृङ्गेरी शारदापीठस्य आस्थानविद्वांसः आसन्, वेदान्तकेसरिणः, तथा तेषां प्रसिद्धिर्वर्तते। तेषाम् इमे शिष्याः। इतोप्यन्यत् किं वक्तव्यं? यथा वेदान्तपरिभाषायाम् उच्यते, यदन्ते वासि पञ्चास्यैः निरस्ता भेदिवारणाः। यदन्ते वासि पञ्चास्यै, येषाम् अन्तेवासिनः एव पञ्चास्याः, तैः अद्वैतिभिः भेदिवारणाः निरस्ताः। तद्वत् नारायणभट्टानां शिष्याः, तेषां समीपे वेदान्तशास्त्रम् अधीतवन्तः एते। अत्र शृङ्गेरी मठस्य सद्विद्यासञ्जीविनी संस्कृतपाठशालायामपि अधीतवन्तः। अनन्तरं बेङ्गळूरुनगरे शृङ्गेरी शङ्करमठे अध्यापनञ्च एतैः कृतं। निरन्तरं येन केन रूपेण ते अध्ययन अध्यापनशीलाः सन्ति। स्वाध्यायप्रवचनाभ्यां न प्रमदितव्यम् इति श्रुतिः वदति। अतः इदानीमपि ते तत्र एतेषां ग्रामः भवति मङ्गळूरु समीपे बोन्देल् इति। ते वृद्धाः सन्तोपि, निवृत्ताः सन्तोपि प्रवृत्ता इव इदानीमपि तेषां समीपे आगत्य तत्रत्याः रामकृष्णमठस्य स्वामिनः, अन्ये च लौकिकाः अधीयते। ते इदानीमपि तथा सश्रद्धं तान् पाठयन्ति। पूर्वम् असकृदेतैः अत्र आगतमासीत्, किन्तु बहूनि वर्षाणि जातानि। सर्वदा वयम् एतेषाम् आह्वाने सन्तोषम् अनुभवामः, यतः ते व्याख्यानेन अस्माकं कृते सन्तोषं जनयन्ति। तादृशाः सज्जनाः, सहृदयाः विद्वांसः अस्माकं प्रार्थनाम् अङ्गीकृत्य अद्य समागताः सन्ति। तेषाम् आगमनेन प्रीतिप्रमुखवचनं स्वागतं व्याहरामि। परिसरनिदेशकान् सम्प्रार्थये तेभ्यः पुष्पगुच्छं प्रयच्छन्तु, अस्माकं स्वागतं ज्ञापयन्तु इति। एवम् अस्याः सभायाः अत्र प्रधान संगोष्ठ्याः प्रधान समन्वयकाः सन्ति आचार्याः नवीनहोळ्ळवर्याः, येषां मार्गदर्शनेन इयं संगोष्ठी सुसम्पन्ना वर्तते। ते च सभायाम् उपस्थिताः। तेभ्योऽपि अहं स्वागतं व्याहरामि। आचार्यान् हंसधर झावर्यान् प्रार्थये तेभ्यः पुष्पगुच्छं प्रदाय स्वागतं कुर्वन्तु इति। एवमेव अस्याः सभायाः अयं विशेषः।
छात्राः ये भागगृहीतारः पूर्वं कदाचित् अनुपस्थिताः अपि इदानीं केचन उपस्थिताः अथवा इदानीं केचन अनुपस्थिताः उभयविधाः सन्ति। बहवः छात्राः समागताः, विशिष्य परिसरस्य विद्वांस अध्यापकाः, न्यायवेदान्त मीमांसा विद्याशाखानाम् अध्यापकाः समागताः सन्ति। एवमेव योजकस्तत्र दुर्लभः, तत्र दुर्लभश्चेदपि अत्र योजकाः संयोजकाः सुलभाः सन्ति। अस्माकं मीमांसा प्राध्यापकाः आचार्याः वेङ्कटेशताताचार्यवर्याः सर्वेभ्योऽपि एकेनैव वाक्येन अहं स्वागतं व्याहरामि। सर्वेभ्यः येषां नाम मया नोक्तं तेभ्यः प्रथमं स्वागतं व्याहृतमिति चिन्तयन्तु विरमामि। स्वागतं व्याहृतवद्भ्यः वेदान्तिभ्यः आचार्येभ्यः गणेश ईश्वरभट्टेभ्योऽपि अहं स्वागतं निवेदयामि। अस्माकं परिसरनिदेशकान् सम्प्रार्थ्ये तेषां पुष्पं प्रदाय स्वागतं द्योतयन्तु इति। इदानीं दिनत्रयव्यापिन्याम् अस्यां सङ्गोष्ठ्यां बहुभिः छात्रैः भागः गृहीतः, विद्वद्भिः अपि भागः गृहीतः। तेषां कीदृशः अनुभवः इति अस्माभिः ज्ञातव्यं। कथम् एतादृशी सङ्गोष्ठी कियद्दूरं सफला इति अस्माभिः ज्ञातव्यमस्ति। तदर्थम् अस्माभिः विद्वांसः प्रार्थिताः, परन्तु विद्वांसः बाह्याः ये आगताः तेषु एकेनापि दिनत्रयं तु न स्थितं। छात्रैस्तु बहुभिः पूर्णतया अत्र स्थितं। तस्मात् छात्राणाम् अनुभवकथनम् इतोपि प्रबलं भवेदिति चिन्तयित्वा मीमांसा विभागस्य छात्रः रवितेजः इदानीम् अनुभवकथनार्थम् आहूयते। श्रीगुरुभ्यो नमः। नमः सर्वेभ्यः। अत्र दिनत्रयव्यापिन्यां कार्यशालायां मया भागो गृहीतः। अत्र प्रत्यक्षप्रमाणविषये बहुभिः विद्वद्भिः तत्तच्छास्त्ररीत्या उपस्थापनं कृतम्। अस्माभिस्तु अत्र स्वशास्त्रे एव तत्तत्प्रमाणविषये अध्ययनं क्रियते इत्यतः पाठनवेलायामपि अन्यशास्त्ररीत्या किं मतं भवति इत्यत्र अनुवादः कदाचित् अन्यथापि भवितुमर्हति इत्यनुभूतम्। अतः तद्रीत्या वस्तुतः तच्छास्त्रे कथम् उपस्थापनं भवति इति ज्ञातुम् ईदृशी कार्यशाला सहकरोति इति अनुभूतम्। यदा तत्तच्छास्त्रीयाः एव विद्वांसः आगत्य अत्र तन्मतम् उपस्थापयन्ति तदानीं वस्तुतः मतं कथमिति ज्ञात्वा समन्वयः कथं कर्तुं शक्यते इति अस्माभिः ज्ञातुं शक्यते। एवमेव अस्माकमपि याः जिज्ञासाः ताः कदाचित् पाठनवेलायाम् अपरिहृताः अपि अत्र यदा विदुषां सम्मेलनं भवति तदानीम् उपस्थापिताः चेत् तासामपि जिज्ञासानां परिहारः अपि अत्र कदाचित् चिन्तनेन लभ्यते इत्यपि अनुभूतं। समये एव बहूनां विदुषाम् आह्वानं जातम् इत्यतः कदाचित् समयलाभः नासीत् इत्यपि कञ्चित् अंशं बोधयितुमिच्छामि। अतः विचारः इतोपि अधिकः यथा कर्तुं शक्यते तथापि व्यवस्थाः भवन्तु इति सम्प्रार्थ्य विरमामि। छात्राः कक्ष्यायां कदाचित् संशयः भवति चेदपि न पृच्छन्ति, केवलं शृण्वन्तः भवन्ति, केचनैव पृच्छन्ति। परन्तु अत्र तु ध्यानं दत्वा विषयं श्रुत्वा पृच्छन्ति संशयान् इति कृत्वा छात्राणाम् अभिनन्दनं करोमि। एवं बालिकानां पक्षतः इदानीं नन्दना केपि इति छात्रा आहूयते अनुभवं प्रस्तोतुम्। श्रीगुरुभ्यो नमः। नमः सर्वेभ्यः सभापतिभ्यश्च। मम नाम नन्दना इति। अहं वेदान्तशास्त्रे द्वितीयवर्षीया अस्मि। अहं पूर्वमपि वेदान्ते तु स्वशास्त्रे तु प्रत्यक्षप्रमाणविषये अधीतमस्ति, किन्तु अन्यशास्त्रेषु कथमस्ति इति मूलतः
जानामि किन्तु तथा गाढतया न जानामि स्म, किन्तु अत्र आगत्य तु ज्ञातमपि। पुनः आधुनिकशास्त्रे तु किमस्ति, कथं भवति, बाल्ये तु पठितमस्ति, किन्तु तथापि इतोपि तस्य पुनरुत्पादनं नाम इतोपि तत् ज्ञातुं शक्तं मया। पुनः नूतनांशानपि ज्ञातं मया, यद्यद् मया त्यक्तमासीत् पठनवेलायां तदत्र ज्ञातं मया। अतः सर्वेषां कृते तदर्थं धन्यवादान् समर्पयामि। धन्यवादाः। एवं स्वानुभवं संक्षेपेण कथितवत्यै नन्दनायै अपि साधुवादाः। इदानीं प्रतीक्षितः कालः। वयम् आचार्याणां वासुदेवकारन्तमहोदयानां भाषणं श्रोतुकामाः स्मः। आचार्यान् सम्प्रार्थये यत् अस्य उपसंहारसत्रस्य मुख्यं भाषणं विदधतु इति। नारायणं पद्मभुवं वसिष्ठं शक्तिन्द्रतत्पुत्रपराशरं च व्यासं शुकं गौडपदं महान्तं गोविन्दयोगीन्द्रमतास्य शिष्यं श्रीशङ्करं मतास्य पद्मपादं हस्तामलकदृश्यं तन्तोटकं वार्तिकारमन्यात् अस्मद्गुरून् सन्ततमानतोऽस्मि। श्रीमद् परमहंस इत्यादि समस्त बिरुदावली विराजमानानां श्रीमद् जगद्गुरूणां चरणारविन्दाभ्यां नमस्कृत्य तथा अत्र उपस्थिताः ये विद्वांसः तथा छात्राः शाङ्कर तत्त्वविषये वचनद्वयं वदामि। यद्यपि अत्र विद्यमानाः प्रायशः सर्वे सर्वान् ज्ञातवन्तः इति मन्ये। अहं मया वेदान्तः अधीतः, परन्तु सम्यक् न वेद्मि। दभ्रमेव वेद्मि। अतः विद्वांसः मद्वचनं श्रूयते चेत् स्वारस्यं न स्यात्। छात्राः श्रूयन्ताम्। अतः तान् प्रति वचनद्वयं वदामि। प्रायशः लोके सर्वे मम सर्वदा सुखं भवतु, दुःखं मा भवतु, किञ्चिदपि मा भवतु इति वदन्ति। परन्तु कथं स्यात् इदं चेत् मोक्षद्वारेव। मोक्षस्वरूपस्तु अन्यथा अन्यथा व्याख्यातम्। तथा च तमेव विदित्वा अतिमृत्युमेति नान्यः पन्था विद्यते अयनाय। आत्मवित् शोकं तरति इत्यादि वाक्यानुसारेण मोक्षः आत्मज्ञानादेव। यः आत्मवित् सः मोक्षं तरति इति श्रुत्या अवगम्यते। आत्मज्ञानं तु प्रायशः सर्वेषां वर्तते।
त्वम् असि किं चेत् भो अहमस्मि अत्र इति सर्वे वदन्ति, नाहमस्मि इति यः कोऽपि न वदति। तथापि आत्मनः स्वरूपं किम् इति विचार्यमाणे दार्शनिकानां वैलक्षण्यम् अभिप्रायवैलक्षण्यं वर्तते। केचन देहे एव आत्मा इति वदन्ति, इन्द्रियाणि आत्मा, मनः आत्मा, विज्ञानवादिनः एवं तत्र देहपरिमाणकः आत्मा, देहात् भिन्नः देहपरिमाणकः आत्मा, एवं तत्र कर्तृत्वभोक्तृत्वादिविशिष्ट आत्मा, केवल भोक्ता इत्यपि वदन्ति। स्थिते चैवं केवल तर्केण कुतचित् तर्कप्रतिष्ठानात् इति सूत्रे उक्तं, नैषा मतिः तर्केण न आपनीया इत्यपि तर्कसाध्यम् इदं ज्ञानं न, किन्तु श्रुतिमतस्तर्कानुसन्धीयताम् इत्यनुसारेण श्रुतौ आत्मनः स्वरूपं कथमुक्तं तथैव ज्ञातव्यं भवति। तदर्थं भगवत्पादैः श्रीशङ्कराचार्यैः श्रुतिमनुसृत्य सर्वान् उद्धर्तुं भाष्यादि प्रस्थानत्रय भाष्यादि नाना ग्रन्थाः शङ्कराचार्यैः विरचिताः। तत्र बहवः विषयाः सन्ति। तत्र शाङ्करतत्त्वोपदेशे सर्वं मिलित्वा एकवाक्येन वक्तव्यं चेत् ब्रह्मसत्यं जगन्मिथ्या जीव ब्रह्मैव नापरः इति सङ्ग्रहवाक्यवत् वर्तते। तत्र ब्रह्मसत्यम् इति ब्रह्म नाम प्रायशः बृहद्बृहिवृद्धो इति धातोः सकाशात् निष्पन्नोऽयं शब्दः। तथा च बृहत्वात् ब्रह्मणत्वात्, व्यापकत्वात् चेतनत्वात्, व्यापकं चेतनं सत् यद्वर्तते तत् ब्रह्म इति उक्तं भवति। लक्षणप्रमाणाभ्यं वस्तुसिद्धिः इति नैयायिकाः वदन्ति। ब्रह्मणः लक्षणं किं, प्रमाणं किं ब्रह्मणि इति चेत् तत्र बादरायणसूत्रे द्वितीये जन्माद्यस्य यतः यस्मात् सकाशात् अस्य प्रत्यक्षतः परिदृश्यमानस्य जगतः जन्मादि भवति, तत् पूर्वस्मिन् सूत्रे अथातो ब्रह्मजिज्ञासा इत्युक्तं। तद् ब्रह्म इति तत्र तटस्थलक्षणं, यद्यपि ब्रह्मणि स्वरूपलक्षणं वक्तुं न शक्यते, तटस्थलक्षणेन ब्रह्म तत्र निरूपितं वर्तते। प्रमाणं तु तृतीयसूत्रे शास्त्रयोनित्वात् इत्यस्मिन् सूत्रे शास्त्रप्रमाणकं ब्रह्म इत्युक्तम्। सत्यं ब्रह्म सत्यं, सत्यं नाम त्रिकालाबाध्यम् इति। तत्र ब्रह्म सत्यमिति वर्तते, तत्र वदामः ब्रह्मैव सत्यम् इति।
असत्यवादके सर्वं वाक्यं सावधारणम् इति न्यायेन। ब्रह्मैव सत्यम् इति एवकारेण इतरव्यावृत्तिः उच्यते। तत्र ब्रह्मेतरति किं वर्तते चेत् प्रत्यक्षतः पश्यामः जगत् चेत् तदेव उत्तरस्मिन् उत्तरं पदं जगत् मिथ्या, परिदृश्यमानस्य जगतः मिथ्यात्वम् उच्यते। एवं प्रत्यक्षतः परिदृश्यमानस्य जगतः चक्षुर्निमील्य मिथ्या इत्युक्ते कथम् अङ्गीकर्तुं शक्यते चेत् तत्र परिदृश्यमानस्य जगतः उपनिषत्सु सर्वत्र जगतः सृष्टिमुक्त्वा अध्यारोप अपवादन्यायेन सृष्टिमुक्त्वा आधार अधिष्ठानं विना जगदिदं तिष्ठति। अधिष्ठानं ब्रह्म, ब्रह्मणि जगत् उत्पत्तिः स्थितिः लयञ्च प्रतिपाद्य, जगदुत्पत्तिः प्रतिपाद्य तदनन्तरं नेह नानास्ति किञ्चन, इह किञ्चन नाना अस्ति, किञ्चिदपि नानात्वं नास्ति इति अध्यारोप अपवादन्यायेन परिदृश्यमानस्य जगतः जगत् ब्रह्मणि आरोप्य तस्य निराकरणं क्रियते। तदेव तत्र नाम अध्यास इति, अतस्मिन् तद्बुद्धिः अध्यासः इति भाष्ये एव कण्ठतः उक्तं वर्तते। तथा च तदेव जगन्मिथ्या इत्यनेन जगतः मिथ्यात्वं। तर्हि श्रुतौ अथवा उपनिषत्सु जीवाः उत्पद्यन्ते इति, यथा विस्फुलिङ्गाः सदृशाः उत्पद्यन्ते एवमेव भावाः उत्पद्यन्ते तथैव लीयन्ते इति वर्तते। तर्हि ब्रह्मेतराः अथवा ब्रह्मेतरः जीवः वर्तते खलु, तस्य नित्यत्वं क्वचित् श्रूयते, तत् कथं सङ्गच्छते इति शङ्कायां जीवो ब्रह्मैव, जीवो ब्रह्मैव, यद्यपि ब्रह्मव्यतिरेकेण लोके पश्यामः किञ्चिज्ञत्वं जीवस्य सर्वज्ञत्वं परमात्मनः, तथा च यद्यपि भेदो वर्तते उक्तरीत्या तथापि जीवः ब्रह्मैव, ब्रह्मव्यतिरेकेण जीवो नास्ति इति तत्र वाक्यं वर्तते। कथं ब्रह्मणि अथवा जीवस्य ब्रह्मत्वं, यद्यपि तत्र महावाक्ये प्रज्ञानं ब्रह्म, तत्त्वमसि, अहं ब्रह्मास्मि इत्यादि स्थले जीवब्रह्मणः अभेदः उक्तः। तत्र कथं तयोः अभेदः चेत् जीवो नाम, यद्यपि जीवो नाम अन्तःकरणावच्छिन्नः अथवा अन्तःकरणप्रतिबिम्बः इति उभयतः वर्तते। तत्र अन्तःकरणावच्छिन्नस्य जीवत्वं, तत्र जीवत्वमिति वदामः, परन्तु अन्तःकरणसहिततया तत् शुद्धं न भवति, अशुद्धं भवति।
तथा च उपनिषत्सु अन्यत्र अथवा भाष्यादिषु जीवशोधनं क्रियते। ಅಂತಃಕರಣೆ ಅಂತಃಕರಣ ವಿಶಿಷ್ಟ ಅಂತಃಕರಣ ಅವಚ್ಛಿन्न इत्युच्यते खलु तद् ಅಂತಃಕರಣस्य जीवत्वं नास्ति, तदावच्छिन्न चैतन्यस्य अपि जीवत्वं नास्ति, तद् विशिष्टस्यैव जीवत्वं। तत्र विशेषणीभूतस्य antःकरणस्य मिथ्यात्वकथनपूर्वकं जीवः शुद्धो भवति। तादृशशुद्धस्य जीवस्य यद्यपि इदानीम् अहं ब्रह्मास्मि इत्यादि स्थले अहं पदेन जीव उच्यते, तत्र जीव इति तदा यदा शुद्धो भवति तदा जीव इति तस्य नाम नास्ति, भूतपूर्वगत्या सः जीव इति उच्यते। इदानीं तत्र उपलक्षणतया जीव इत्युच्यते। काकवद्देवदत्तगृहम् इत्यत्र यथा देवदत्तगृहे इदानीं काको नास्ति, पूर्वमासीत्, तद्वत् पूर्वम् अन्तःकरणावच्छिन्नः आसीत्, इदानीम् अन्तःकरणम् अविद्यया भग्नं। तादृशपूर्वं सः एतस्य विशिष्टैक् इति कृत्वा तस्य जीव इत्युक्तं। तथा च शुद्धस्य जीवस्य ब्रह्मणा सह अभेदः भवत्येव। अतः जीवो ब्रह्मैव न परः इति। तथा च सर्वेषु महावाक्येषु यद्यपि अहं ब्रह्मास्मि इत्यत्र अहं वदन्ति तत्रापि क्वचित् जीवं प्रथमतः उक्त्वा शोधनं कृत्वा शुद्धस्य जीवस्य ब्रह्मणा सह अभेदः उच्यते। क्वचित् ब्रह्मणा स्वरूपं प्रतिपाद्य तदनन्तरं जीवेन सह अभेदः उच्यते। तत्त्वमसि इत्यनेन तत् त्वमसि तत्पदेन ब्रह्म उच्यते, यत् तत् तदेव त्वमसि इति ब्रह्मणा सह जीवस्य अभेदः। तथा च वेदान्ते अद्वैतवेदान्ते इदं सङ्ग्रहवाक्यं मया यदुक्तं तदेव वास्तविकं शुद्धस्य जीवस्य ब्रह्मणः सह अभेदः। तत्र वेदान्त सूत्रभाष्ये ईक्षतेर्ना शब्दम् इत्यादि अनेकानि सूत्राणि सन्ति। तत्र ब्रह्मेव सत्यमित्युक्तं, ब्रह्मेतरत् साङ्ख्यादि परिकल्पितानां प्रधानादीनां स्थितिः का चेत् तेषां तत्र ब्रह्मभिन्न तेषां सर्वेषां कल्पितत्वम् इति ब्रह्मभिन्नत्वेन ते न सन्ति इति ईक्षते न शब्दम् इत्यादि सूत्र विवरणसमये भाष्यविवरणसमये तेषां ब्रह्मभिन्नेन नास्ति इति कृत्वा ब्रह्म एव सत्यं त्रिकालाभाद्यम् इत्युच्यते। तथा च एतावान् उक्त्वा अवकाशः दत्तवतां कार्त्यज्ञं समर्प्य अहमत्र विरमामि। ज्ञानवृद्धाः वयोवृद्धाः आचार्याः वासुदेवकारन्तमहोदयाः अद्वैतवेदान्तप्रतिपाद्यं सारं स्तोकेन कालेन सरलशैल्या अस्माकं पुरस्तात् उपस्थापितवन्तः। तेषां प्रणतिपुरस्सरं सान्दर्भिकधन्यवादं व्याहरामि। इदानीम् अस्माकं निदेशकान् आचार्यान् हंसधरझामहोदयान् सम्प्रार्थये अध्यक्षभणित्या अस्मान् उद्बोधयन्तु इति। ॐ
यं शैवासमुपासते शिवेते ब्रह्मेति वेदान्तिनो बौद्धा बोधेते प्रमाणपटवः कर्तेति नैयायिकाः अर्हन्नित्यथ जैन शासनरता कर्मे इति मीमांसका सोऽयं वो विदधातु वाञ्छितफलं त्रैलोक्यनाथो हरिः शारदा शारदां भोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं क्रियात् सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम् श्रीराम जय राम जय जय राम श्रीराम जय राम जय जय राम श्रीराम जय राम जय जय राम। मान्यमान्याः अद्यतन सभायाः मुख्यातिथयः शास्त्रमूर्तयः विद्वांसः वासुदेव कारन्तमहोदयाः कार्यक्रमस्यास्य समन्वयकाः आचार्याः गणेश ईश्वर भट्ट महोदयाः आचार्याः नवीन होल्ल महोदयाः पुनश्च संचालकाः ताताचार्य महोदयाः समक्षे विराजमानाः सम्मान्याः प्राध्यापकाः प्रियांसः छात्राः छात्र्यश्च अत्र भारतीय दर्शनशास्त्राध्ययन अनुसंधान केंद्र द्वारा संचाल्यमाना दिनत्रय व्यापिनी विद्वद्गोष्ठी इदानीं संपूर्णतां याति। तत्र दर्शनेषु प्रत्यक्ष प्रमाण विमर्शः इति विषयमधिकृत्य नैकानि उद्बोधनानि व्याख्यानानि विद्वद्भिः समुपस्थापितानि अस्माकं छात्राः लाभान्विताः संज्ञाताः। अतः अत्यन्तम् अस्माकं कृते पुनश्च छात्राणां कृते सर्वेषां कृते भागधेयं नात्र संदेहः। वस्तुतः दर्शनशास्त्रं विशिष्य भारतीय दर्शनं समग्रेपि जगति विस्तृतं विद्यते। भारतीय दर्शनस्य अध्ययनार्थं संसारे बहवः देशाः सन्ति, ततः समागच्छन्ति अत्र भारते भारतीय दर्शनस्य अध्ययनार्थं। तथाभूतं शास्त्रम् अत्र सहजतया तज्जन्यं ज्ञानं व्याख्यानम् उद्बोधनं भवद्भिः प्राप्यते इति नूनमेव भागधेयं भवताम्। तदत्र इदानीं समापनसत्रमस्ति। तस्मिन् सत्रे इदानीम् अस्माकं प्रार्थनाम् अङ्गीकृत्य समागताः सन्ति अस्माकं मुख्यातिथयः शास्त्रमूर्तयः तपोमूर्तयः। अतः तेषां कृते सादरं सप्रणामं कार्तज्ञं परिसरपक्षतः व्याहरामि। अस्माकं सम्मान्याः प्राध्यापकाः विद्वांसः कार्यक्रमस्यास्य साफल्ये अत्यन्तं परिश्रमं कृत्वा तत्र स्वीयं समयं दत्तवन्तः। अतः तेषां समेषां कृते साधुवादं व्याहरामि। छात्राणां कृते साशीर्वादं साधुवादम् उक्त्वा विरमामि। विस्तरात् जयतु संस्कृतं, जयतु भारतम्।
वाग्मिनः अस्माकं निदेशकाः हितेन सारेण च वचनेन अध्यक्षभाषणम् अत्र उपस्थापितवन्तः। तेषामहं सान्दर्भिकं धन्यवादं व्याहरामि। इदानीम् अहम् अस्य विद्वद्गोष्ठ्याः अस्याः समन्वयकान् आचार्यान् नवीनहोळ्ळवर्यान् सम्प्रार्थे यत् धन्यवादभाषणं विदधतु इति। नित्याय निर्विकाराय निरवध्याय योगिने निष्कलाय निरीहाय शिवाय गुरवे नमः। श्री गुरुभ्यो नमः। पंचदश दिनेभ्यः पूर्वम् आसीत् सप्ताहव्यापिनी कार्यशाला। इदानीं समाप्तिमेति दिनत्रयव्यापिनी विद्वद्गोष्ठी। छात्राणाम् उपयोगाय आयोजितः आसीत् प्रथमः कार्यक्रमः। विदुषाम् अपि तोषाय छात्राणाम् उपयोगाय आयोजितः एषः द्वितीयः कार्यक्रमः। कार्यक्रमस्य लक्ष्यम् आसीत् छात्राणां सर्वेषां दर्शन अध्येतॄणां ज्ञानलाभः भवतु, जीवनस्य कश्चन प्रकाशः भवतु। दर्शनानाम् अध्ययनेन अग्रे किं कर्तव्यमिति सर्वेषामपि लोकानाम् अध्येतॄणां काचित् जिज्ञासा भवति, प्रश्नः भवति। अतः छात्रैः किञ्चित् दिग्दर्शनं प्राप्तव्यमिति धिया अस्माभिः आयोजितः एषः कार्यक्रमः। यद्यपि अत्र चिन्तनार्थं कीदृशः कार्यक्रमः कथम् आयोजनीयः इत्यस्मिन् विषये अस्माकं चिन्तनार्थमपि महान् समयः नासीदेव। जानन्ति एव सर्वे, अध्यापकाः वयं सर्वे अत्यन्तं त्वरया एव आयोजितवन्तः वयं सर्वे मिलित्वा, यतोहि अन्तिमकाले मासद्वय अभ्यन्तरे एव अस्माभिः एषः कार्यक्रमः सम्पादनीयः आसीत्। अधुना अस्माकम् अभ्यागतवर्यैः यथा उपदिष्टं तथैव मानादीनां मेयसिद्धिः इत्युच्यते। मेयसिद्ध्या किं? प्रमाणविमर्शः कृतः, प्रत्यक्षप्रमाणस्य विमर्शः कृतः, ततः किं मानादीनां मेयसिद्धिः नाम प्रमेयस्य सिद्धिः, प्रमेयस्य निश्चयः। प्रमेयनिश्चयेन किं भवति, अनन्तरं किं भवेत्? प्रवृत्तिर्जायेत। हतं ज्ञानं क्रियाशून्यम्। ज्ञानवानस्ति किमपि न करोति तर्हि किं प्रयोजनं, व्यर्थं ज्ञानं। यदि ज्ञानं प्राप्तमस्ति प्रमाणात् तर्हि तेन ज्ञानेन अवश्यं प्रवर्तेत जनः। हिते प्रवर्तेत, अहितात् निवर्तेत। तदानीमेव तस्य हितप्राप्तिर्भवति, फलप्राप्तिर्भवति। अन्तिमं फलं किं? सुखप्राप्तिः, दुःखनिवृत्तिः, मोक्षः इत्यपि उच्यते। तस्यां दिशि अस्माकम् अग्रिमव्यवहारः कथं भवेत्, अग्रिमप्रवृत्तिः कथं भवेत्, अग्रे कस्यां दिशि अस्माभिः प्रवर्तनीयम् इति छात्राः चिन्तयन्तु। यद्यपि अस्य ज्ञानस्य सम्पादनं जातम् इति नास्त्येव। अत्र ज्ञानं ज्ञानमिति यदुच्यते, यथा वेदान्ते प्रसिद्धमस्ति आत्मनः स्वरूपभूतं ज्ञानम् एवं वृत्तिरूपं ज्ञानमिति। वृत्तिरूपं ज्ञानमेव लोके प्रसिद्धमस्ति। तस्य ज्ञानस्य अलमिति नास्ति, समाप्तिरिति नास्ति। स्वप्रकाशभूतं यत् आत्मनः स्वरूपभूतं यत् ज्ञानं तत् प्राप्तव्यम् अस्माभिः। तदेव अस्ति अस्माकं सर्वेषामपि मनुष्याणां जीवनस्य लक्ष्यं। मोक्षः इत्यपि तदेव खलु उच्यते। तदर्थम् अस्माभिः तस्यां दिशि प्रवर्तनीयम्। वेदो नित्यमधीयतां तदुदितं कर्मस्वनुष्ठीयताम् इति आचार्याणाम् उपदेशः। स्वाध्याय प्रवचनाभ्यां न प्रमदितव्यं। स्वाध्यायः कर्तव्यः, प्रवचनं कर्तव्यं, तावदेव न धर्मञ्चर। हितं कर्म कर्तव्यम्, अहितात् निवर्तनीयं। तदानीं हितस्य आचरणात् अहितात् निवृत्त्या अस्माकं लक्ष्यम् अस्माकं गोचरो भवति,
लक्ष्यप्राप्तिर्भवति। आचार्याः वासुदेवकारन्तवर्याः यथा अनुष्ठानवेदान्तिनः सन्ति तथैव अस्माकमपि जीवनम् अनुष्ठानवेदान्तोपेतं स्यात्। शास्त्रं वर्तते केवलम् उपदेशाय न, प्रवचनाय न, केवलं स्वाध्यायाय न, अपि तु अनुष्ठानाय। इदानीं शास्त्राणां काचन दुर्दशा अस्ति इति यदि मन्यते तर्हि तत्र कारणम् एतदेव अस्ति, अनुष्ठानविमुखता। केवलं प्रवचनं कुर्मः, किम् अध्ययनं कुर्मः एव, परन्तु शास्त्रेषु उपदिष्टाः ये विचाराः सन्ति तेषां कार्यान्वयनं न क्रियते इति महान् खेदः। तस्मात् तस्यां दिशि अस्माभिः दृष्टिः प्रसारणीया। तत्र अस्माकं महात्मानः ये भवन्ति ते एव आदर्शत्वेन स्वीकर्तव्याः। सर्वेषामपि अस्माकं प्रायः कुत्र दृष्टिः भवति, तस्मिन् विश्वविद्यालये तथा अस्ति, बहिः तस्मिन् विद्यालये एवमस्ति, तर्हि अस्माकमपि तथा भवतु इति। वयम् अस्माकम् आदर्शाः भवेम, न तु अन्ये अस्माकम् आदर्शाः। अस्माकं संस्कृतविश्वविद्यालये अस्ति, तत्रापि दर्शन अध्येतारः वयं, न तु केवल संस्कृत अध्येतारः। दर्शनं नाम अत्यन्तम् उत्कृष्टं ज्ञानं, ज्ञानेषु उत्कृष्टम्, अत एव खलु उच्यते अध्यात्मविद्या विद्यानाम्। भगवतः श्रीकृष्णस्य वचनमेतत्, अध्यात्मविद्या विद्यानां सर्वश्रेष्ठविद्या अस्ति अध्यात्मविद्या। अध्यात्मविद्यायाः प्राप्तये वयमागताः चेत् अस्माकं दृष्टिः पशुदृष्टिः तुल्या न भवेत्। तस्यां दिशि छात्राः सर्वेपि प्रवर्तन्ते इति वयम् आशास्महे। अस्मिन् कार्यक्रमे मुख्य अभ्यागतत्वेन आगताः ये सन्ति आचार्याः वासुदेवकारन्तवर्याः, ते मम अध्यापकाः आसन् 35 वर्षेभ्यः पूर्वं। 89-शतके वर्षे नाम 1989 यदा अहम् अत्र पाठशालायां प्रविष्टः, मासद्वयं विलम्बेन अहम् आगतः आसम्। तदानीं केचन पाठः समाप्तः, ये समाप्तः पाठः तान् पुनः पाठितवन्तः मह्यमिमे। अनन्तरम् एते अत्र बेङ्गळूरुशङ्करमठेपि चिरम् अध्यापकः आसन्, वेदान्तपाठम् अकुर्वन्। सरलाः भवन्ति इमे, तादृशाः अस्माभिः प्राप्ताः इति तेभ्यः हार्दं कार्तज्ञं व्याहरामि। निदेशकान् अहं सम्प्रार्थये तेभ्यः फलसमर्पणपूर्वकं सम्माननं विधीयतामिति। स्वागतवचनकाले गणेशेश्वरभट्टवर्यैः उक्तरीत्या अस्माकं माननीयाः कुलपतयः सन्ति निदानभूताः अशेषस्य अस्य कार्यक्रमस्य। अतः ते अवश्यम् अस्माभिः स्मर्तव्याः सन्ति। तेभ्यः अपि अधुना कार्तज्ञं विज्ञापयामि अस्माकं परिसरपक्षतः। एवं सर्वदा प्रवर्तमानाः ये कार्यक्रमाः तेषां सर्वेषामपि मार्गदर्शकाः भवन्ति अस्माकं परिसरस्य निदेशकाः। अस्मिन्नपि कर्मणि अस्मिन्नपि कार्यक्रमे समुपस्थिताः सन्ति। तेभ्यः आचार्येभ्यः हंसधर झावर्येभ्यः हार्दं धन्यवादं विज्ञापयामि। गणेशेश्वरभट्टवर्यान् सम्प्रार्थये तेभ्यः फलप्रदानेन कार्तज्ञं विज्ञापयन्तु इति। अस्यां विद्वद्गोष्ठ्यां बहवः विद्वांसः अस्माभिः आहूताः, बहवः आगताः। यद्यपि केचन आगन्तुं न शक्नोमि इति अवदन्,
तथापि बहवः विद्वांसः आगताः, अतः तेभ्यः सर्वेभ्योऽपि विद्वद्भ्यः कार्तज्ञं निवेदयामि। एवं पूर्ववदेव अत्रापि चतस्रः समितयः अस्माभिः सङ्घटिताः आसन्। तत्र आचार्याणां सूर्यनारायणभट्टवर्याणां नेतृत्वे एका समितिः आसीत्। तत्र बहवः अध्यापकाः कार्यमकुर्वन्। पुनश्च आचार्याणां गणेश ईश्वरभट्टवर्याणां नेतृत्वे काचन समितिः आसीत्। तत्रापि बहवः अध्यापकाः आसन्। ततः परम् आचार्याणां वेङ्कटेशताताचार्यवर्याणां नेतृत्वे काचन समितिः आसीत्। तत्रापि अनेके अध्यापकाः आसन्। एवं डाक्टर् विश्वनाथ हेगडे महोदयस्य नेतृत्वे काचित् समितिः आसीत्। तत्रापि अनेके अध्यापकाः आसन्। एवं रीत्या सम्भूय त्रिभिः विभागैः न्याय मीमांसा वेदान्त विद्याशाखा प्राध्यापकानां सर्वेषामपि सहयोगेन परस्परसहयोगेन एषा विद्वद्गोष्ठी साफल्यमवाप्नोदिति एतेभ्यः सर्वेभ्योऽपि प्राध्यापकेभ्यः हार्दं कार्तज्ञं निवेदयामि। छात्राः अपि अत्र आधिक्येन समुपस्थिताः आसन्। यद्यपि मध्ये मध्ये केचन आयान्ति केचन नायान्ति इति आसीत्। कालान्तरे श्रद्धया पूर्णतः उपस्थिताः भवन्ति इति अस्माकं विश्वासः। यतोहि शास्त्रगोष्ठी यदा प्रचलति तदानीम् अवश्यं छात्रैः तत्र उपस्थाय श्रोतव्यो मन्तव्यो निदिध्यासितव्यः। तत्त्वज्ञानस्य त्रीणि साधनानि। तत्त्वज्ञानं नाम केवलम् आत्मतत्त्वज्ञानमिति न। यत्किमपि एकं तत्त्वं ज्ञातव्यं चेत् तत्र इमानि त्रीणि सोपानानि भवन्ति। किम्? आदौ श्रवणं, ततः परं मननं, ततः परं निदिध्यासनं। श्रवणकाले सर्वं न ज्ञायते। अस्माकमपि एषा स्थितिः आसीत्। पाठशालायाम् अस्माकम् अध्ययनकाले किं काव्यकोश लघुसिद्धान्तकौमुदी प्रभृतीनाम् अध्ययनमासीत्। अनन्तरं तर्कसङ्ग्रह मुक्तावली प्रभृतीनां ग्रन्थानाम् अध्ययनमासीत्। तस्मिन्नपि समये अस्माकं नियमः आसीत्, यदा तत्र विद्वत्सभा प्रचलति तदानीं छात्रैः तत्र उपस्थातव्यं, श्रोतव्यमिति। किमपि न ज्ञायते तथापि श्रोतव्यं। ततः परं किञ्चित् ज्ञायते, तथापि श्रद्धया पूर्णं श्रोतव्यं। ततः परं किञ्चित् अधिकं ज्ञायते। संस्कारस्तु आदितः आरभ्य भवति। आदितारभ्य यत्किमपि वयं शृणुमश्चेदपि ततः संस्कारः भवति। स च संस्कारः जन्मान्तरीय संस्कारं प्रबोधयति, दुर्बलमपि प्रबलं करोति, अविद्यमानं नूतनम् उत्पादयति, विद्यमानं प्रबलं करोति। अतएव कदाचित् अस्माकं झटिति किमपि स्फुरति खलु। झटिति किमपि स्फुरति इत्युक्ते नूतनं किमपि आयाति इति न। पूर्वं यत् सुप्तमासीत् तदिदानीम् उद्बोधितं। कथम् उद्बोधितं? श्रवणसंस्कारवशात्। तस्मात् श्रवणं व्यर्थमिति न चिन्तनीयं। बहूनां छात्राणां मनसि एवं भवति, तत् न ज्ञायते तर्हि किमर्थं तत्र उपवेष्टव्यम् इति। सा भावना न भवेत्। श्रवणेन, श्रद्धया श्रवणेन अवश्यं संस्कारः भवति। किमपि न ज्ञातं चेदपि, किमपि न ज्ञातम् इत्युक्ते ज्ञानस्य प्रत्यक्षं न जातमिति। निर्विकल्पकम् अप्रत्यक्षं, निर्विकल्पकं तु उत्पन्नमेव, भवन्तः न जानन्ति। पश्चात् किं भवति? किञ्चिदेव अवगतम् इति। ततः परं किञ्चित् अधिकं विज्ञायते। मम अनुभवानुसारं छात्राः सर्वेपि इतः लाभान्वितः भवन्त्येव यदि भवन्तः उपविश्य श्रद्धया शृण्वन्ति। तादृशः मूर्खः कोऽपि नास्ति अस्माकं विश्वविद्यालये। अतः छात्रैः अवश्यं श्रोतव्यं। श्रुतवन्तः एव सन्ति। अतः छात्रेभ्यः पुनरेकवारं साधुवादं विज्ञापयामि। पुनश्च अस्माकं सङ्गणकप्राध्यापकाः डाक्टर् रवीश्वर्याः, अनन्तरं संयुक्ता महोदया इति अनयोः अपि महान् सहयोगः आसीत्। ततः ताभ्यामपि हार्दं कार्तज्ञं निवेदयामि। एवं रीत्या ये अत्र अस्य कार्यक्रमस्य साफल्ये कृतसाक्ष्याः ये सन्ति तेभ्यः सर्वेभ्योऽपि कार्तज्ञं निवेद्य विस्तरात् विरमामि।
एवम् अस्य कार्यक्रमस्य समन्वयकाः आचार्याः नवीनहोळ्ळमहोदयाः अस्य कार्यक्रमस्य प्रयोजनप्राप्तिः कथं स्यात् इति उद्बोधनपूर्वकम् अत्र धन्यवादभाषणम् अपि प्रस्तुतवन्तः। तेषामपि अहं प्रणामपूर्वकं धन्यवादं व्याहरामि। अहं निदेशकवर्यान् सम्प्रार्थये फलप्रदानेन तेषां सम्माननं कुर्वन्तु इति। इदानीम् अभ्यागतानां किञ्चित् त्वरया गमनं निश्चितमस्ति। तस्मात् अयं कार्यक्रमः ईषदवशिष्टः अस्ति। पूर्वमेव धन्यवादसमर्पणम् अत एव कारितं। किञ्चित् अस्माकं ये स्वागतभाषणम् अकुर्वन् आचार्याः गणेशईश्वरभट्टाः तेषामपि फलप्रदानेन सम्माननं कर्तुम् अहं निदेशकवर्यान् सम्प्रार्थये। इतः परम् अत्र भागगृहीतॄणां प्रमाणपत्रवितरणं सम्माननं भविष्यति। अहं निदेशकान् अनुरुन्धे किञ्चित् 5 निमेषपर्यन्तं स्थित्वा छात्रान् उत्साहयन्तु इति। तत्र मास्तु अत्र स्थापयतु। सम्यक् प्रमाणपत्रं ये स्वीकुर्वन्ति तेषाम् एवम् अत्र ये पञ्जीकरणं कृतवन्तः तेषु 3 एव प्रसन्तु। भवति निरञ्जनभट्टः, श्यामसुन्दरभट्टः। अस्य कार्यक्रमस्य समायोजने बहुभिः भृशं कार्यं विहितमस्ति। तत्र छात्राणां वा भवतु अध्यापकानां वा भवतु स्थितिः कीदृशी इत्युक्ते कार्यं सततम् एतावदस्ति यत् अत्र विषयम् उपस्थापयितुं श्रोतुं वा अवकाशः एव नास्ति। तावत् कार्यमस्ति। तथापि कैश्चित् विषयाः उपस्थापिताः। इदानीम् अहम् आचार्यान् श्यामसुन्दरभट्टान् सम्प्रार्थये यत् उपायनं प्रमाणपत्रं च स्वीकुर्वन्तु। तदपि स्वीकर्तुम् एतेषाम् अवसरः नास्ति। तावत् कार्यम् अस्माभिः दीयते। एवमेव अस्माकं वेदान्तविद्याशाखायाः अध्यापकाः निरञ्जनभट्टमहोदयाः अपि अत्र अस्तु आगत्य ते स्वीकरिष्यन्ति। एवं बहु व्यापृताः सन्ति। इदानीं छात्राः अत्र न दृश्यन्ते इति आपत्तिर्नास्ति, यतः छात्राः अत्र बहु उपकुर्वन्ति। बहिर्गत्वापि उपकारः कर्तव्यो भवति तैः। परन्तु अत्रैव स्थित्वा उपकर्तव्यम् इति कश्चन निर्बन्धः अस्ति अस्माकं शोधच्छात्रायाः मनस्विन्याः। तया तु बहिर्गत्वा नोपकर्तव्यम्, अत्रैव स्थित्वा उपकर्तव्यमस्ति। अतः सा अत्र स्थिता अस्ति। तस्याः अपि फलं प्रदाय सम्माननं कुर्वन्तु इति अहं निदेशकान् सम्प्रार्थये। इदानीम् अहं निरञ्जनभट्टाः आगताः सन्ति। तेषां सम्माननं कुर्वन्तु इति निदेशकान् सम्प्रार्थये। एवं छात्रेभ्यः प्रमाणपत्रं वितरन्तु इति अहं निदेशकान् सम्प्रार्थये। छात्राः क्रमशः आगच्छन्तु। अद्वैतघोषः
प्रमाणपत्रं स्वीकृत्य निर्दिष्टे स्थाने हस्ताक्षरं कृत्वा उपविशन्तु छात्राः। अग्रिमा भारती होसमनी। तृतीया लघाटे मुक्ता श्रीपाद। अग्रिमः सुधन्वा आर्। ततः वलुष्का बहुगुणा, बहु दूरात् आगन्तव्यमस्ति। श्रीकृष्ण गोपाल भट्टः। लक्ष्मीः, राजेश्वरी, अंकिता, अच्युतः आर् हेगडे, घनश्याम भट्टः, रवितेजः एम्.एस्, अंकिता, अंकितायाः अस्तु जातं खलु, कथं अस्तु इदं स्वीकृत्य चित्रं स्वीकरोतु, अनन्तरम् अत्रैव स्थापयतु, चिन्ता। सुब्रह्मण्य भट्टः, विनायक एस्.एन्. एवं भोजनसमितिः इत्युक्ते अत्यन्तं मुख्यसमितिः भवति। अपेक्षिता समितिः अत्यन्तं प्रीतिं जनयति। अतः इमे छात्राः अत्यन्तम् अस्माकं प्रीतिपात्राणि भवन्ति। श्रीवत्साङ्कः प्रतिदिनं वेदघोषं कृत्वा श्रद्धया अत्र उपविश्य विषयान् श्रुत्वा लाभं प्राप्तवान्। नन्दना केपी, वर्णना एस्, वाग्देवी एन्, देवदेवन आर्, विवेक शर्मा, सिंदूरा, सुधन्वा भट्टः, जोशी भार्गवः, वाणी हेगडे, अस्ति वा? सत्यप्रमोदः एच्.वि. नास्ति नास्ति, इदम् अवशिष्टमस्ति। पश्चात् अस्माकं निदेशकेभ्यः धन्यवादाः। एतावता अयं कार्यक्रमः समाप्तिमेति शान्तिमन्त्रेण इमं कार्यक्रमम् अत्र उपसंहरामः। समापनात् पूर्वम् इदं ज्ञापयामि, अस्माकं मीमांसा प्राध्यापकाः वेङ्कटेशताताचार्यवर्याः बहु परिश्रम्य इमं कार्यक्रमम् आयोजितवन्तः। तेभ्यः अपि धन्यवादान् समर्पयामि। पुनश्च निदेशकान् निवेदयामि तेभ्यः फलप्रदाय तेषां समाधानं कुर्वन्तु इति। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु
मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः।